श्री विष्णुपाद संभूते शंभु मूर्धनि निवासके द्विजानां प्रत्ययार्थं च उपादस्मात् समुद्भवा स्मरणात् पापशमने पीते सुज्ञानदायिनी शंभुमूर्धि सदा भासे उपादस्मात् समुद्भवा जगतामघनाशाय भुवनत्रय वाहिनी जाह्नवीति च विख्याते उपादस्मात् समुद्भवा भगीरथ प्रयत्नेन संभवे भुवने ततः भागीरथीति विख्याते उपादस्मात् समुद्भवा वंदे वाराणसी वासां वंदे पतितपावनीं वंदे त्रिपथगां गंगां वंदे त्वां कूपसंभवां तव कल्लोलपूरैश्च त्वं ग्रामं विशशोभने ब्राह्मणानां सुबोधाय मद्वाक्यं सफलं कुरु उपसंहर पूरञ्च कूपे तिष्ठ सुमंगले भूयान्मातस्तव ख्यातिः कूपस्थानोद्भवेति च सहस्रमुख संकीर्णे शतशब्द विलंबिनी महामुद्धरापदम्बोधेः नास्ति मे गतिरन्यथा एतत् स्तवं च यज्जिह्वा पठत श्रुते शुचिः सर्वपाप विनिर्मुक्तः विष्णुलोकं स गच्छति एतद् ग्रामस्थ कल्याण स्थैर्यार्थं जगदीश्वरी तवापि कूपतो येऽस्मिन् स्थैर्यं भवतु कामदे प्रतिदर्शे च तोयेऽस्मिन् विशेषाद् वृश्चिके शुभे भक्त्या ये तु प्रकुर्वन्ति स्नानं तान् पावयानघे वाराणस्यान्तु विश्वेश सन्निधौ तनुमार्जनं कुर्वतां यत्फलं मातः तदत्रापि प्रयच्छनः भगीरथ मनोभीष्ट सिद्धये भुवनाश्रिते ब्राह्मणानां मनःपूर्त्यै मम कूपे स्थिरा भवा शंभो भवन्नाम निरंतर अनुसंधान भाग्येन भवन्तमेव यद्येष सर्वत्र तथा अन्त्यजे अद्य पश्यत्यहो कोत्र कृतः अपराधः अस्त्वेष मन्तुः पितृयज्ञनिष्ठे गंगाप्लवो यः विहितः अपचित्यै दूरात्तु तन्नाम जपेन शुद्धिः न स्यात् कथं मे स्मृतिः अर्थवादः तन्नामनिष्ठा नहि तावती मे श्रद्धा यतः कर्मसु न प्रदग्धा त्रैशंकवं मे पशुपान्तरायः मुच्येय तस्मात् कथमार्तबन्धो यद्यद्यते श्राद्ध विनष्टिः इष्टा ओहं ततः
ततः अन्यच्चरितुम् अन्यच्चरितम् समर्थः समर्थः श्राद्धे वृताः श्राद्धे वृताः पूर्वदिनोपवासाः पूर्वदिनोपवासाः नान्यत्र भुञ्जीयुः नान्यत्र भुञ्जीयुः इदं तु खिद्ये इदन्तु कृत्ये श्रद्धालवः श्रद्धारवः श्राद्धविघातभीत्या स्वातविघातभीत्या स्वात्मोपरोधम् आत्मापराधं विगणय्य विगणय्य धीराः धीराः यत् प्रोचुः यत्प्रोचुः अत्र अत्र अपचितिम् अपतितिं वहन्तः महान्तः तत्रोचितं यत् ततोदितं यत् दयया विधेहि विधेहि गंगाधरा गङ्गाधरा त्वद्भजनान्तराय भजनान्तराय भीत्या नित्या गृहे गृहे कूपकृत उपकृत अवगाहः अवगाहः जानेन जानेन तीर्थान्तरम् तीर्थान्तरम् अद्य गंगाम् अद्य गङ्गा आसादयेयं कथम् आस्वादयेयं पदम् आर्तबन्धो अहं नाहं तपस्वी तपस्वी सगरान्भवायः सहरान्भवायः जानेन जन्नुः जानेन जन्युः चरति क्ववेति चरति क्वचेति शम्भो शम्भो जटाजूटम् जटाचूटम् अपावृणुष्व अपावृणस्व इति इति अभ्यर्थने अभ्यन्तरे ज्ञानमयम् ज्ञानमयं वराकः वराहः गंगाधराख्या गङ्गाधराख्या गतिरत्र नान्या गजरत्र नान्यः तामाश्रये कामाश्रये संकटमोचनाय सङ्कटमोचनाय गंगाधराख्या गङ्गाधराख्या गतिरत्र नान्या गजरत्र नान्या तामाश्रये